అర్చత ప్రియమే దాదు అర్చత అర్చందు పుత్రగా ఉదపురన్న దుష్వర్చత అర్చత ప్రార్చత పుండరీకాక్ష పుండరీకాక్ష పుండరీకాక్షాయ నమః ब्रह्मांडे नासिकिंचना नेन्द्रे ब्रह्मो देवो न भूतो न भविष्यति आवाहयामि स्थापयामि पूजयामि धूपमाग्रापयामि भवे दिव्ये नाना ग्रंथै सुदम्मितः आग्रेय सर्वदेवानां धूपोऽयं प्रतिरुह्यताम् धूर्वधूर्वन्तं धूर्वदयो अस्मान् धूर्वदितं धूर्वयं वयं धूर्वामस्मिन् देवानामसि प्रियमेधातो अर्चत अर्चन्दपुत्रका उदपुरन्न दुष्वर्चत अर्चत प्रार्चत ओम दीपेस्वजात वेदो बद्धन्निरु जिम्मम पशोगस्रमक्यमावह दीवरंच दिशो दिशा ओम मानोहिगुंसे जात वेदो गामश्वं पुरुषं जगद अभिप्रदज्ञागहि श्रिया मा परिपादया ओम तत्विष्णो परमं पदगुं सदा पश्यन्ति सूरयः देवे वचक्षुरादधौ तत्विप्रासो विपन्यवो जागृवान् सस्यमिन्धते विष्णोर्यः परमं पदम् ओम रं जगज्योतिरूपाय नमः समर्पयामि धूपमाग्रापयामि दीपं सन्दर्शयामि प्रार्चत प्रियमेधातो अर्चत अर्चन्दपुत्र अपानाय स्वाहा व्यानाय स्वाहा ओम गानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे नमः मध्ये मध्ये पाणियं समर्पयामि उत्तराबोधनं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि कर्पूरमंगलनीराजनदीपं संदर्शयामि
ब्रह्मदापूर्णंदधादे अस्य प्राणादपानद्यन्दश्चरदिरोचना यक्षन्महिषस्सुवः यत्वा क्रुद्धः परो वपमन्यो नायदवर्त्या सुकल्पमग्ने दत्तव पुनस्त्वोद्दीपजामसि इत्ते मन्यो परो तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनि देवे वसुन्धरा स्यात् वसुधा देवे वासवे ब्रह्मवचदपिद्रुणां श्रोत्रं जक्षुर्मनः देवे हिरण्यगर्भिणे देवे प्रसोवरे सदने सत्यायने सीद समुद्रवते सावित्रे मनो देवे मह्यते महोधरणे महोद्यधिष्ठते शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रवत्ने व्यापिनि धनसिज इह माधवे माधवप्रिया लक्ष्म्या ॐ या फलिनीर्या अफला पुष्पायाश्च पुष्पिणी बृहस्पति प्रदोदासानो मुञ्जन्वगोहतः तद्विष्णोः परमं पदगो सदा पश्यन्ति सूरयः दिवि वचक्षुरा दधो तद्विप्रासो विपन्यवो जागृवां सस्यमिन्धरे विष्णोर्यत् परमं पदम् ॐ राष्ट्रो धारयतां ध्रुवं ध्रुवं ध्रुवेण हविषा कस्मै देवाधिब्रुवन् अयं च ब्रह्मणस्पतिः सुमुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु तथास्तु मैडम राम मैडम सर
Please subscribe Pragna Media. Please like, share, subscribe to Pragna Media. Pragna Media, please do like, share and subscribe. Please subscribe to Pragna Media. Please like, share and comment if you like the video. Pragna Media.